भगवान विष्णु मंगलं मंगलं पुण्डरीकाक्षं मंगलं गरुडध्वजा माधवं माधव विष्णु माधवं माधवं हरे स्मरन्ति साधवा नित्यं सकलकार्येषु माधवा। ॐ अपवित्र हुं पवित्र वः सर्वावस्थंगतविभाजस्वेत पुण्डरीकाक्षं सर्वाभ्यन्तरं श्रुति। ॐ पापं पापकर्मं पापात्मा सम्भवं त्राहि मां पुण्डरीकाक्षं सर्वपापं हररि सर्वदुःखं हररि सर्वक्लेशं हररि। ॐ वटुकामन्त्रेस्य हारं करोषि दृष्टिविसन्नाः वटुर्वे देवता वटु ग्रहणे निरेज्वगाः। ॐ नतशिरुसमश्यामं पद्माक्षं वितवासं कदम्बमालिनं कृष्णं ध्यायति नासिदृगति। ॐ चन्दनस्य महापुण्यं पवित्रं पापनाशनं आपदा नित्यं लक्ष्मी वसते सर्वदा। ॐ गङ्गेश्च यमुनेश्चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जले सनिधुर्भव कुरुक्षेत्र गया गङ्गा प्रवाह पुष्कराणि श्वेतादि कुलतीर्थानि संप्लव्य कालद्यं भव गङ्गामाद्यां गङ्गाद्यं प्रायच गङ्गाद्यं सर्वार्थायच। ॐ विष्णु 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 श्री शुक्लं धरं विष्णु शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नं प्रशान्तये सृष्टि सकल कल्याणं भाजनं तत्र जायते पुरुषोत्तम नित्यं वदामि शरणं हरि। शङ्खचक्रगदापाणि द्वारकान्यातुतो गोविन्द पुण्डरीकाक्षं रक्ष मां समागतः। ॐ विष्णु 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 अद्याः पुण्यानि भूपरदेशे तं माघमासि शुक्लपक्षेत्ररस्यं तिरुवासरसि यदं यथास्थानमसेतु भमादिग्रहजोगलगोकरणमुहूर्तं कालकं शोषणविशिष्टायं पुण्यतीर्थु। वत्सस्य पुत्र सौम्यनारायण आचार्य। ॐ वत्सस्य पुत्रेस्य सौम्यनारायण नाम्ने देववीरब्रह्मणं एतां पुत्राय रामनारायण आचार्य रामनारायण नाम्ने देवशर्मणं एताः। এটা তো মানসিক সেମିତି কিছু নাই କରିବା କଥା ଖାଲି ଆଉ ନାଇଁ। ଆମର ଜନ୍ମଦିନ ପାଇଁ ତାର ହଉଛି ନାରାୟଣ ସତ୍ୟନାରାୟଣ ପୂଜା ପ୍ରୀତ୍ୟର୍ଥେ ଗଣପତये ପଞ୍ଚଦେବତାଃ ଘଟପୂଜା କ୍ରମଣେ ସଂକଳ୍ପ କର୍ମ୍ୟଂ କରିଷ୍ୟ। 3 ଜଣ ତଳେ ଗଡ଼େଇ ଦିଅ। ଶୁଭଂ ଭବନ୍ତୁ ଶୁଭଂ ଭବନ୍ତୁ ଶୁଭାନିର୍ଭବନ୍ତୁ। ଗୁଆଟା ତା ଭିତରୁ ବାହାର କରିଦିଅ, ପାତ୍ରୀଟା ଉଲଟେଇ ତା ଉପରେ ଗୁଆଟା ରଖ। ଟିକେ ପୂଜାର ଅଛି, ପୂଜା ସାରି କଥା ହଉଛି। ହଁ। ॐ स्वस्ति भवं स्वस्ति भवं स्वस्तानि भवः। गुआटा बोलते। ॐ क्लीं कृष्णाय गोविन्दाय गोपीजन्नं भवाय नमो नारायणाय भगवते वासुदेवाय नमः। ॐ भूर्भुवस्वतस्सवितुर्वरेण्यं भर्गदेवस्य धीमहि धियो प्रचोदयात्। ॐ भूर्भुवस्वतस्सवितुर्वरेण्यं भर्गदेवस्य धीमहि धियो प्रचोदयात्। ॐ भूर्भुवस्वतस्सवितुर्वरेण्यं भर्गदेवस्य धीमहि धियो प्रचोदयात्। ॐ पञ्चामृतं पञ्चामृतस्नानं पञ्चदेवताभ्यो गणपतये पञ्चदेवताभ्यो पञ्चामृते स्नानं समर्पयामि। ॐ गणनं त्वां गणपतिं हवामहे गणं त्वां प्रियपतिं हवामहे निधिनं त्वां निधिपतिं हवामहे वस्वर्ममहं गणपतये नमः। गणपतिं माभयामि गणपतये अत्रागच्छ। ॐ वरुणाय नमः वरुणं माभयामि वरुणाय अत्रागच्छ। ॐ आदित्यादि नवग्रह्य नमः नवग्रह्य माभयामि नवग्रह्य अत्रागच्छ। ॐ इन्द्रादि दशदिगपालभ्य नमः दशदिगपालभ्य माभयामि दशदिगपालभ्य अत्रागच्छ। ॐ ग्रामदेवताय नमः ग्रामदेवताय माभयामि ग्रामदेवताय अत्रागच्छ। यः गच्छ यः तिष्ठ अधिष्ठानं कुरङ्गाबाहुन संस्थापन सनिबोधन सकलीकरण अवगुण्ठन धैर्यमुद्रा महामुद्राङ्ग मूर्तिमुद्राङ्ग दशमुद्रा। ॐ गं गणपतये पञ्चदेवताभ्यो आसनो नमः गणपतये पञ्चदेवताभ्यो पादासनो नमः गणपतये पञ्चदेवताभ्यो पाद्यं नमर्घ्यं स्वाहा गणपतये पञ्चदेवताभ्यो गन्धपुष्पाणि बहुशः गणपतये पञ्चदेवताभ्यो धूपं स्वाहा गणपतये पञ्चदेवताभ्यो दीपं स्वाहा धूपदीपार्थे असार्थे आचमन्यं सदा। स्वोपकरणमसि नैवेद्याय नमः। ओम धर्माय नमः, ज्ञानाय नमः, ऐश्वर्याय नमः, ब्रह्मणे नमः, महालक्ष्मी नमः। गणां त्वां गणपतिं हवामहे, गणं त्वां गणपति हवामहे, निधिनं त्वां निधिपतिं हवामहे, वस्वर्मं गणपतये त्वां सर्वताभ्यमुख्यमूर्तनैवेद्यं स्वाहा। ओम प्राणाय स्वाहा, पानाय स्वाहा, व्यानाय स्वाहा, दानाय समानाय स्वाहा। चन्द्र नैवेद्यम् आचमन्यं सदा। ओम आयुर्देहि दशुर्देहि श्रं देहि त्वमेव तं पुत्रं पौत्रान् शैवं देहि मे गणनायक। ओम गणपतये त्वमचरणारविन्दे भक्तिपुष्पं समर्पयामि। ओम वरुणेश्यं स्तम्भनवसे वरुणेश्यं ऋतुसदनमासि वरुणेश्यं ऋतुसदनमासिदम्। ओम वरुणाय त्वमचरणारविन्दे भक्तिपुष्पं समर्पयामि। ओम आकुशेनं रजासवर्तमानं निवेशयनं मृत्युञ्जयनं हिरण्यं सवितारथेनं देवादेवस्यनं इत्यादि नवग्रहभ्यः त्वमचरणारविन्दे भक्तिपुष्पं समर्पयामि। ओम इन्द्राग्निजमनृत्यं नळनं दनन्दिपः शङ्कर पदमजनिष्ठं नमतो पातो सर्वदा इन्द्रादि दशदिगपालभ्यः त्वमचरणारविन्दे भक्तिपुष्पं समर्पयामि। ओम स्थानेश्वरि नमस्तुभ्यं रूपसख्यं पदायिने स्थानकाम प्रदे सदा मङ्गलकारिणि मा ग्रामदेवताय त्वमचरणारविन्दे भक्तिपुष्पं समर्पयामि। गणपतये पञ्चदेवताभ्यं स्थानं स्त्रीं तिरुभवम्। ॐ अपवित्रं पवित्रावास्रवास्तं जलविभाजस्वतकुण्डलिकाख्यं सर्वभ्यन्तरं शुद्धं पापं पापक्रमं पवात्मः सम्भवं त्राहिमं कुण्डलिकाख्यं सर्वभ्यन्तरं शुद्धं नमो नारायणाय तिरुपगोत्राय सत्यपञ्चदेवताभ्य शुद्ध स्नानं समर्पयामि। ॐ अखण्डमण्डलाकारं व्याप्तदीनं चराचरं तद्विष्णु परं पदं सदा पश्यन्ति सूरयं। नमो नारायणाय नमः। नमो नारायणं अभियामि। नमो नारायणाय उत्तरागच्छ। ॐ नमो नारायणाय आसनं नमः। ॐ नमो नारायणाय पादासनं नमः। ॐ नमो नारायणाय पद्मे नमः स्वाहा। ॐ नमो नारायणाय गन्धं नमः गन्धपुष्पाणि भूषान्। ॐ नमो नारायणाय धूपं स्वाहा। ॐ नमो नारायणाय दीपं स्वाहा। ॐ नमो नारायणाय धूपदीपार्थे रसार्थे आचमन्यं सदा। ॐ सूर्य नारायणाय मार्कण्डभैरवाय आदित्याय साई संहिताय सूर्य नारायणाय नमः। सूर्य नारायणं माभ्यामि। सूर्य नारायणाय त्रागच्छ। ॐ सूर्य नारायणाय आसनं नमः। ॐ सूर्य नारायणाय पादासनं नमः। ॐ सूर्य नारायणाय पद्मे नमः स्वाहा। ॐ सूर्य नारायणाय गन्धपुष्पाणि भूषः। ॐ सूर्य नारायणाय धूपं स्वाहा। ॐ सूर्य नारायणाय दीपं स्वाहा। सूर्य नारायणाय मार्कण्डभैरवाय दीपधूपार्थे रसार्थे आचमन्यं सदा। ॐ गणनं त्वां गणपतिं हवामहे, गणं त्वां प्रियपतिं हवामहे, निधिनं त्वां निधिपतिं हवामहे, वस्वर्ममहं गणपतये नमः। गणपतिं माभ्यां गणपतये अत्रागच्छ। ॐ गं गणपतये आसनो नमः। ॐ गं गणपतये पादासनो नमः। ॐ गं गणपतये पद्मे नमः स्वाहा। ॐ गं गणपतये गन्धपुष्पाणि। ॐ गं गणपतये धूपं स्वाहा। ॐ गं गणपतये दीपं स्वाहा। ॐ गणपतये दीपधूपार्थे रसार्थे आचमन्यं स्वाहा। ॐ त्र्यम्बकं ददामहे सुगन्धे दृष्टिवर्धनं हृवारे भगवन्नाथं मूर्तमुख्यं अमृतात्। ॐ नमः शिवाय महेश्वराय नमः। महेश्वरं माभ्यामि। महेश्वराय अत्रागच्छ। ॐ महेश्वराय आसनो नमः। ॐ महेश्वराय पादासनो नमः। ॐ महेश्वराय पद्मे नमः स्वाहा। ॐ महेश्वराय गन्धपुष्पाणि भूषः। ॐ महेश्वराय धूपं स्वाहा। ॐ महेश्वराय दीपं स्वाहा। महेश्वराय दीपधूपार्थे रसार्थे आचमन्यं सदा। ओम सर्वमंगलमंगलं शिवे सर्वार्थ साधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते। माँ गौरी देव्यै नमः। गौरी देव्यै माध्यामि माँ गौरी देव्यै प्रारच। ओम माँ गौरी देव्यै आसनो नमः। ओम माँ गौरी देव्यै पादासनो नमः। ओम माँ गौरी देव्यै पाद्यं नमः जलकं स्वाहा। ओम माँ गौरी देव्यै गन्ध पुष्पाणि वौषः। ओम माँ गौरी देव्यै धूपं स्वाहा। माँ गौरी देव्यै दीपं स्वाहा। माँ गौरी देव्यै धूपदीपार्थय सार्थयाचमन्यं स्वाहा। ओम नमो नारायणाय किरपकम्राय सत्यप्रपञ्चदेवताभ्यो यजमानस्य पूजागुणां सन्तुष्टं वरदो भवान्।